गणेश अथर्वशीर्ष। हरि ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं सत्यं वच्मि। अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्मयाः त्वं सच्चिदानन्दद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो वितेति, त्वं भूमिरापो नलो नीलो नभः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसितं तारेण रुद्धम्। एतत्त्वमनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारः शान्त्यरूपं बिन्दुरुत्तरूपं नादः संधानं संहिता सन्धिशेषः। गणेशविद्या गणकऋषि निषद्र गायत्री छन्दः गणपतिर्देवता। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्धहस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं अच्युतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वराः। नमः व्रातपतये नमः गणपतये नमः प्रथमपतये नमस्ते स्थूलम्बोदराय एकदन्ताय स ब्रह्मभूयाय कल्पते स सर्वतः सुखममेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाशयति प्रयुजानो अपापो भवति सर्वत्राधियानो अपि विन्धो भवति धर्मार्थकाममोक्षं च विदति। इदम् अथर्वशीर्ष शिष्यान् न देयं यो यदि मोहाद्यास्ति तं तमनेन साधयेत अनेन गणपतिं विषिचति।